नारायणीयं 81வது दशकं नरकवधम् इतरपट्टमहिषिகளின் विवाहम्। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूय सहु खलु तया याज्ञसेनी विवाहम्। पार्थप्रीत्यै पुनरपि मनाग् आस्थितो हस्तिपुर्यां चक्रप्रस्थं पुरमपि विभो संविधायागतो भूः। भद्रां भद्रां भवदवरजां कौरवेणार्त्यमानां त्वद्वाचा तामहृत कुहनामस्करी शक्रसूनुः। तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं चक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः काण्डवप्रीणिताग्निः। शत्रुत्रस्तां प्रणयविवसां देवपैतृष्वसेयीं राज्ञां मध्ये सपति जहृषे मित्रविन्दामवन्तीं। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषभरां सप्तमूर्तिनिमेषात्। भद्रां नाम प्रददुरतते देवसन्दर्तनाद्याः तत्सोदर्यां वरद भवत सापि पैतृष्वसेयी। पार्थाद्यैरपि अकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा स परमवृता लक्ष्मणां मद्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमधुश्चेष्टितानि। मितायातं पक्षिप्रवरम् अधिरूढस्वमगमो वहन्नङ्के भामाम् उपवनमिह अरातिभवनं। विभिन्दन् दुर्गाणि त्रिटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरुताः शोणितपुरम्। मुरस्मं पञ्चास्यो जलदिवनमद्याद् उतपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता। चतुर्दन्तै दन्तावल पतिभिरिन्दानसमरं रताङ्गेन छित्त्वा नरकमकरोश्चीर्णनरकम्। स्तुतो भूम्या राज्यं सपति भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिगयित नागानिजपुरं। कलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलम्। भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं चक्राद्यैर्महितः समं दयितया जिस्त्रीषु दत्तह्रिया। हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रम् अभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः। कल्पद्रुं सत्यभामा भवनभुवि सृजन् व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितवहुपुः लालयन् केलिभेदैः। आश्चर्यान्नारदालोकित विविधगति तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालये स। गुरुवायूरप्पा चरणं। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्दा गोविन्दा।